राष्ट्रपति पदासीना द्रौपदी मुर्मु पूर्वोत्तर यात्रायां गता अस्ति। अद्य मेघालय राज्याय प्रदास्यति विकास परियोजना परम उपहारं। तुरास्थलस्य बल्जेक विमानपत्तनस्थले स्वयं सहायता समूह सदस्यान् संबोधयेत्। प्रधानमंत्री नरेंद्र मोदी आंध्र प्रदेश केरल राज्ययोः यात्रायां गतः। पला समुद्रम स्थले राष्ट्रीय सीमा शुल्क अप्रत्यक्षकर नार्कोटिक्स इति अकादम्याः नवं परिसरम् उद्घाटयेत्। तावत् सायं प्रधानमंत्री कोच्चिस्थले समाचरेत् मार्गप्रचारम्। प्रभोः श्रीरामस्य स्वागतार्थं सज्जिता अयोध्या। अद्य प्रभृति समारभेत प्राणप्रतिष्ठायाः पूजनविधिः। जनवरी मासस्य 22 दिनाङ्के मध्याह्ने 20 कालांशोत्तर 12 वादनतः प्राणप्रतिष्ठा विधास्यते। सकलमपि उत्तरभारतं शीतप्रकोपेण अस्ति पीडितं। राष्ट्रीय राजधानीं समेत्य अनेकेषु भागेषु दृश्यता प्रायः शून्यमिता। ऋतुविज्ञान विभागानुसारं साम्प्रतम् अपि शीतात् नैव उपशमनम्। क्रीडावार्तासु इंडियन ओपन बैडमिंटन टूर्नामेंट इत्येतस्याः प्रतियोगितायाः समारंभः अद्य प्रभृति। एशिया खेलानां कांस्यपदक विजेता एच.एस. प्रणोयः अथ राष्ट्रमंडल खेलेषु उत्कृष्ट क्रीडकः लक्ष्यसेनः प्रतियोगितायां सुष्ठु प्रदर्शनं कुरुताम् इति अस्ति आशा। अपि च रांची नगरे अनुवर्तमाने FIH महिला हॉकी ओलंपिक क्वालिफायर इति प्रतियोगिताक्रमे अद्य भारतस्य स्पर्धा इटली दलेन सह समाचरेत्। जयेन समं भारतीय दलस्य उपान्त्यचक्रे प्रवेशस्य भवेत् प्रयासः। अभिवादे अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। राष्ट्रपति पदासीना द्रौपदी मुर्मु मेघालय असम इति राज्यद्वयस्य त्रिदिनात्मिकीं यात्राम् उद्दिश्य गतदिने गुवाहाटी नगरं प्राप्तवती, यत्र सा तुरास्थलस्थे PA संगमा क्रीडाङ्गणे मेघालय क्रीडानां शुभारम्भं कृतवती। कार्यक्रमे राष्ट्रपतिना समम् अनेके गणमान्याः अपि सहभागितां कृतवन्तः। तत्रान्तरे सांस्कृतिककार्यक्रमः जनानां कृते विशेषाकर्षणकेन्द्रत्वेन आसीत्। अद्य यात्रायाः द्वितीयदिवसे राष्ट्रपतिः बाल्केज विमानपत्तने स्वयं सहायता समूहानां सदस्यान् संबोधयिष्यति। तथा च आभासीय माध्यमेन तुरायां नूतनस्य एकीकृत प्रशासन परिसरस्य आधारशिलां स्थापयिष्यति। सा मावफलांग इति स्थले एकां सभाम् अपि संबोधयिष्यति। सहैव आभासीय माध्यमेन उन्नत रोंगजेंग मांगसांग एडोकग्रे रोड इति मार्गस्य मेरांग रानी गोडाउन अजरा रोड इति मार्गस्य च उद्घाटनं करिष्यति। प्रधानमंत्री अद्य प्रभृति द्विदिवसीयायां दक्षिण भारत यात्रायाम् अस्ति। प्रधानमंत्री अद्य आंध्र प्रदेशे राष्ट्रीय सीमा शुल्क अप्रत्यक्षकर नार्कोटिक्स इति अकादम्याः नूतन परिसरस्य उद्घाटनं करिष्यति। प्रधानमंत्री भारतीय राजस्व सेवायाः 74तमस्य समूहस्य 75तमस्य समूहस्य च अधिकारी प्रशिक्षुभिः वार्तां करिष्यति। तत्रैव प्रधानमंत्री भूटान देशस्य रॉयल सिविल सेवायाः अधिकारी प्रशिक्षुभिः सह अपि संवादं करिष्यति। एतत् अनन्तरं प्रधानमंत्री कोच्चि नगरे मार्गं प्रचारं करिष्यति। श्वः तावत् प्रधानमंत्री केरलस्य गुरुवयूर मन्दिरे दर्शनं पूजां च अनुष्ठास्यति। सः त्रिप्रयार श्रीरामस्वामी मन्दिरे अपि पूजां समाचरिष्यति। अवधेयं यत् कोच्चि यात्रावधौ प्रधानमंत्री 400 कोटि रूप्यकाणां प्रमुखाधारभूत परियोजनानाम् उद्घाटनम् अपि करिष्यति। श्रीराम जन्मभूमि मंदिरे रामलला इत्येतस्य प्राणप्रतिष्ठाम् आलक्ष्य अद्य प्रभृति समारब्धम् अनुष्ठानं जनवरी मासस्य 22 दिनाङ्के सम्पूरयिष्यते। रामजन्मभूमि न्यासपक्षतः 7 दिनात्मकः सम्पूर्णः अपि कार्यक्रमः सम्प्रस्तुतं गतः। एतदनु अद्य प्रायश्चित्त कर्मकूटीति पूजनेन समम् आयोजनस्य समारम्भः विदध्यात्। ततः अनन्तरं जनवरी मासस्य 17 दिनाङ्के मूर्तेः मंदिर परिसरे प्रवेशः विधास्यते। ततः च प्रतिदिनं एकाधिवासानुष्ठानं समाचरिष्यति।
भगवतः बालस्वरूपस्य रामलला इत्येतस्य प्रतिमा जनवरी मासस्य 18 दिनाङ्के गर्भगृहे निर्धारिते आसने स्थापयिष्यते। भवद्भिः अवधेयं यत् गतेषु 70 वर्षेषु पूजिता वर्तमानप्रतिमा अपि नूतने गर्भगृहे एव स्थापयिष्यते। अयोध्यानगर्यां भव्ये दिव्ये प्रभोः श्रीराममन्दिरे जनवरी मासस्य 22 दिनाङ्के आयोक्ष्यमाणं भगवतः श्रीरामस्य बालस्वरूपस्य प्राणप्रतिष्ठा समारोहम् उद्दिश्य सजवं सज्जताः समाचर्यमाणाः सन्ति। प्राणप्रतिष्ठा समारोहम् आलक्ष्य अयोध्यानगरीं समेत्य सम्पूर्णे अपि विश्वे महान् उत्साहः अस्ति। अस्मिन् सन्दर्भे श्रीरामजन्मभूमितीर्थक्षेत्रस्य महासचिवः चम्पतरायः वार्ताहरैः सह संवादं कृतवान्। तेन प्राणप्रतिष्ठा कार्यक्रमस्य विस्तृतसूचनाः प्रदत्ताः। प्राणप्रतिष्ठायाः पूजनकर्म अद्य प्रभृति आरभ्य जनवरी मासस्य 21 दिनाङ्कं यावत् प्रचलिष्यति। जनवरी मासस्य 22 दिनाङ्के अपराह्नस्य 20:12 एकवादनं यावत् प्राणप्रतिष्ठा भविष्यति। प्रतिष्ठा की पूजन विधि कल 16 जनवरी से प्रारंभ हो जाएगी। पूजन विधि के लगभग सभी कार्य 21 जनवरी तक चलेंगे। 22 जनवरी को प्राण प्रतिष्ठा के लिए जो न्यूनतम आवश्यक पूजन विधि है वो होगी। जिस प्रतिमा की प्राण प्रतिष्ठा होनी है वो आप सब जानते हैं पत्थर की है। हमारे अनुमान से 150 किलो से 200 किलो के बीच में उसका वजन होगा। खड़ी प्रतिमा 5 वर्ष का बालक का स्वरूप 18 जनवरी को प्रतिमा गर्भगृह में अपने आसन पर खड़ी कर दी जाएगी। अत्र क्रमे अयोध्यानगर्यां भव्ये दिव्ये प्रभोः श्रीराममन्दिरे श्रीरामस्य बालस्वरूपस्य रामलला इत्येतस्य प्राणप्रतिष्ठा समारोहम् आलक्ष्य जनसामान्यं भवतु साधुसन्ताः वा सम्पूर्णमपि विश्वं मोदमनसा जनवरी मासस्य 22 दिनाङ्कं प्रतीक्षमाणम् अस्ति। तावत् स्वामिनारायणसम्प्रदायसम्बद्धः अक्षरधाम प्रमुखः महामहोपाध्यायः स्वामी भद्रेशदासः श्रीराममन्दिरनिर्माणविषये किम् उक्तवान् इति जानीमः। अयोध्याधाम्नि भव्यमन्दिरे भगवतः श्रीरामस्य मर्यादा पुरुषोत्तमस्य मूर्तेः प्रतिष्ठा भवति। अतीव आनन्दस्य अयम् अस्माकम् उत्सवः। सम्पूर्णः स्वामिनारायणसम्प्रदायोऽपि अस्मिन् उत्सवे सम्मिलितः। अस्माकं गुरुवर्याः परमपूज्य प्रकटब्रह्मस्वरूपाः महन्तस्वामीमहाराजाः अपि अतीव उत्साहेन गौरवेण आनन्देन च अस्य उत्सवे सम्मिलिताः सन्ति। तैः आदिष्टम् अस्माकं सर्वेषु अपि मन्दिरेषु अक्षरधामसु भव्यतया दिव्यतया च अस्य उत्सवस्य आयोजनं कर्तव्यम्। अद्य अहं वार्ताद्वयं वक्तुम् इच्छामि। इयं या तिथिः वर्तते प्रतिष्ठायाः तिथिः पौषशुक्लद्वादशी। पञ्चाङ्गदृष्ट्या अस्माकं पञ्चाङ्गग्रन्थेषु इयं तिथिः इतः अनन्तरं प्रतिष्ठा द्वादशी इति नाम्ना प्रसिद्धा भवेत्। अपि च योऽयम् उत्सवः वर्तते प्रतिष्ठायाः उत्सवः, सः उत्सवोऽपि भविष्यति काले प्रतिष्ठा दीपावली इति नाम्ना प्रसिद्धः भवेत्। एका दीपावली भगवता श्रीरामेणैव दत्ता। इयम् अपरा दीपावली द्वितीया दीपावली अपि प्रतिष्ठा दीपावली इति भगवता श्रीरामेणैव दत्ता। एवं प्रकारेण सम्पूर्ण स्वामिनारायण संप्रदायः इदानीम् आनन्दम् अनुभवति, गौरवम् अनुभवति, सन्तोषम् अनुभवति। दिव्योऽयम् उत्सवः, भव्योऽयम् उत्सवः। जयतु श्रीरामः, जयतु श्रीरामः। प्रधानमंत्री नरेंद्र मोदी दृश्य श्रव्य माध्यमेन पीएम जनमन इत्यस्याः योजनायाः केंद्रीय प्रशासनस्य अन्य योजनानां च लाभार्थिभिः सह वार्तां कृतवान्। प्रधानमंत्री 1 लक्षेभ्यः लाभार्थिभ्यः 40,500 कोटिरूप्यकाणाम् आवासानां प्रथमं धनराशिपुटकं प्रदत्तवान्।
प्रधानमन्त्री उक्तवान् यत् जनमन योजनया विगत 2 मासाभ्याम् 80,000 संख्याकानाम् अतिवञ्चित आदिवासी जनानाम् आयुष्मान् पत्रकाणि विनिर्मितानि। सहैव 30,000 संख्याकेभ्यः जनेभ्यः कृषक सम्मान राशिः प्रदत्तः तथा च 40,000 संख्याकानां जनानां वित्तकोषेषु अधिकोषलेखाः उद्घाटिताः। सकलमपि उत्तरभारतं शीतप्रकोपेण अस्ति पीडितं। राष्ट्रियराजधानीं समेत्य अनेकेषु भागेषु दृश्यता प्रायः शून्यमिता। ऋतुविज्ञानविभागानुसारं साम्प्रतम् अपि शीतात् नैव उपशमनं भविष्यति। इंडिया ओपन बैडमिंटन टूर्नामेंट इत्येतस्याः प्रतियोगितायाः अद्य प्रभृति समारम्भः भवेत्। अत्रान्तरे एशिया खेलानां कांस्यपदकविजेता HS प्रणोयः अथ राष्ट्रमण्डलखेलेषु उत्कृष्टक्रीडकः लक्ष्यसेनः प्रतियोगितायाः समारम्भं कुरुताम्। अथ द्वयमपि क्रीडकं सुष्ठु प्रदर्शनम् अपि करिष्यति इति आशा अस्ति। रांची नगरे अनुवर्तमाने FIH महिला हॉकी ओलंपिक क्वालिफायर इति प्रतियोगिताक्रमे अद्य भारतस्य स्पर्धा इटली दलेन सह समाचरेत्। अत्रान्तरे भारतीय दलस्य जयेन समम् उपान्त्यचक्रे प्रवेशस्य प्रयासः भवेत्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।